जातवेदसि सुनवंहसो मम राति यतो निदाति वेदः स नः पर्षदति दुर्गा निविश्वासिन्धुम् दुरिता त्यग्निः तामग्निवर्णाम् तपसा ता ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवी गुं प्रपद्ये सुतरसितरसे नमः अग्ने त्वम् पारयाणव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पूच्छ पृथ्वी बहुला न उर्वी भव तोकायतनयायसयोः विश्वानिनो दुर्गः दुरिताति दुरितातिपर्षी अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकम् बोध्यविता तनूनाम् पृतनाजितगुम् सहमानमुग्रमग्निगुम् हुवेम परमा छदस्तात् स नः परिषदति दुर्गानि विश्वा क्षामद्देवो अतिदुरिताप्त्यग्निः रत्नोषि कमीढ्यो अध्वरेषु सनाच्छ होत सत्सी स्वाम् छाग्ने तनुवम् पिप्रयस्व स्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयि जो निषक्तम् तवेन्द्र नाकस्य पृष्टमभि संवसानो वैष्णवीम् कात्यायनाय कात्याह्यनाय विद्महे कन्यकुमारि धीमहि तन्नो धुर्गिः प्रचोदयात्